शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सुषुप्त्यवस्थामधिकृत्य विचारः प्रवर्तते। तत्र जाग्रत्स्वप्नभोग्यपदार्थज्ञानाभावेपि साक्ष्याकारं सुखाकारम् अवस्थाज्ञानाकारं च अविद्यायाः वृत्तित्रयम् अभ्युपेयते। सुषुप्तौ तिस्रः वृत्तयः अभ्युपेयन्ते। साक्ष्याकारावृत्तिः, अविद्याकारावृत्तिः, सुखाकारावृत्तिः इति तिस्रः वृत्तयः। अहंकाराभावाच्च न एका विशिष्टवृत्तिः सुषुप्त्यभावप्रसंगाच्च। तत्र एका विशिष्टा वृत्तिः कुतो नाङ्गीक्रियते? वृत्तित्रयं पृथक् पृथक् कुतः अङ्गीक्रियते इति चेत्, विशिष्टवृत्तिः अहंकारे सत्येव भवति इति सिद्धान्तिनः कश्चिन्नियमो वर्तते। विशिष्टवृत्तिः अहंकारे सत्येव भवति। विशिष्टवृत्तिः इत्युक्ते यथा नीलः पटः इति वृत्तिरस्ति इति चिन्त्यताम्, अथवा अहं नीलं पटम् अनुभवामि इति काचित् वृत्तिर्वर्तते। तत्र वृत्तिः वस्तुतः एका एव वर्तते। अहं नीलं पटम् अनुभवामि इति वृत्तिः। किन्तु अस्यां वृत्तौ विषयत्रयं वर्तते। पटत्वाकारः भासते, पटत्वं भासते, नीलत्वम् अपि भासते। अहम् इत्यहंकारोऽपि अस्यामेव वृत्तौ भासते इति वस्तुतः विषयत्रयं वृत्तौ भासते एकस्यामेव वृत्तौ इति कृत्वा ईदृशी वृत्तिः विशिष्टवृत्तिः इत्युच्यते। अहं नीलं पटम् अनुभवामि इत्यस्य अर्थः नीलपटानुभव नीलत्वविशिष्ट पटत्व विशिष्ट विषयक अनुभववान् अहम् इत्येका वृत्तिः। तत्र नीलत्वेन पटः विशेष्यते, पटेन ज्ञानं विशेष्यते, तज्ज्ञानविशिष्टः अहम् इति एका एव वृत्तिर्वर्तते इति इयं विशिष्टा वृत्तिः। किन्तु ईदृशी विशिष्टा वृत्तिः अहंकारे सत्येव भवति। किन्तु सुषुप्तौ अहंकारः नास्ति। अहंकारः लीनः वर्तते सुषुप्तौ, कारणे लीनो वर्तते इति कृत्वा तत्र विशिष्टावृत्तिः अङ्गीकर्तुं न शक्यते। तस्मात् पृथक्तया वृत्तित्रयम् अङ्गीकार्यं भवति इत्यभिप्रायः। इदानीं कश्चन एवम् आशङ्केत,
अहङ्कारे सुषुप्तौ अहङ्कारः कुतो नाभ्युपेयते इति। यदि सुषुप्तौ अहङ्कारः अभ्युपगम्यते तर्हि सुषुप्त्यभावः स्यात्, सा सुषुप्तिरेव न स्यात् इति। सुषुप्त्यभावप्रसङ्गाच्च यस्याम् अवस्थायाम् अहङ्कारः नास्ति तादृशी अवस्था एव सुषुप्तिः। तस्मात् सुषुप्त्यभावप्रसङ्गाच्च अहङ्कारः तत्र अभ्युपगन्तुं न शक्यते, तस्मात् तत्र विशिष्टवृत्तिरभ्युपगन्तुं न शक्यते इति कृत्वा तत्र पृथक्तया वृत्तित्रयम् अङ्गीकार्यं भवति। अत एव वृत्तिरूपस्य उपलम्भस्य अभावात् न प्रलये अतिव्याप्तिः। पूर्वं सुषुप्तेः लक्षणमुक्तमासीत्, न किञ्चिदवेदिशम् इति कारणमात्रोपलम्भः सुषुप्तिः इति। इदं सुषुप्तेः लक्षणं, न किञ्चिदवेदिशम् इति कारणमात्रोपलम्भः सुषुप्तिः। कारणमात्रस्य उपलम्भः सुषुप्तिः। कारणमात्रस्य उपलम्भः इत्युक्ते तत्र कारणाकारा वृत्तिः अस्ति इत्यभिप्रायः। कारणाकारा काचित् वृत्तिः सुषुप्तौ वर्तते इति। वृत्तिरेव उपलम्भशब्देन विवक्षिता भवति। इदानीं कश्चन एवं चोदयेत्, सुषुप्तौ अपि यदि अत्र उपलम्भशब्देन वृत्तिः न विवक्ष्यते चेत् तत्र किं भवति इति चेत् सुषुप्तेः लक्षणस्य प्रलये अतिव्याप्तिर्भवेत्। तत्कस्मादित्युक्ते प्रलयं नाम किं, प्रलयः नाम कः? प्रलयः इत्युक्ते तत्रापि कारणम् एव तिष्ठति, कार्यं नास्ति, कार्यं सर्वं कारणरूपेण लीनं सत्तिष्ठति। स एव प्रलयशब्देन व्यवह्रियते। यदि सुषुप्तौ अपि कारणमात्रम् अस्ति इति सुषुप्तेः लक्षणं क्रियते चेत् यस्याम् अवस्थायां कारणमात्रं वर्तते सा अवस्था सुषुप्तिः इति लक्षणं क्रियते चेत् तस्य लक्षणस्य प्रलये अतिव्याप्तिः स्यात् इति। सुषुप्तिलक्षणे अतिव्याप्तिदोषः भवेत्। तस्मात् प्रलये अतिव्याप्तिपरिहारार्थं सुषुप्तेः लक्षणे किञ्चित् निवेशनीयं भवति। तत् किम् इति चेत् कारणमात्रोपलम्भः इति। अत्र उपलम्भपदेन वृत्तिर्विवक्षिता। तत्र कारणाकारा वृत्तिर्वर्तते। सुषुप्त्यवस्थायां कारणाकारा काचित् वृत्तिरङ्गीक्रियते, किन्तु तादृशी वृत्तिः प्रलये नास्ति इति। प्रलयात् सुषुप्तेर्वैलक्षण्यं सिद्ध्यति। तस्मात् अस्य लक्षणस्य प्रलये अतिव्याप्तिः परिहृता भवति इत्यभिप्रायः। अत एव इत्युक्ते सुषुप्तौ वृत्त्यङ्गीकारेणैव
वृत्तिरूपस्य उपलम्भस्य अभावात् प्रलये वृत्तिरूपः उपलम्भः नास्ति। उपलम्भशब्देन सुषुप्तिलक्षणे उपलम्भशब्देन वृत्तिर्विवक्षिता। वृत्तिरूपस्य उपलम्भस्य प्रलये अभावात् न प्रलये अतिव्याप्तिः सुषुप्तिलक्षणस्य प्रलये अतिव्याप्तिर्नास्ति। इदानीं प्रलयेपि वृत्तिः नास्ति इति कथं वक्तुं शक्यते इति कश्चन चोदयेत्। तत्रेदमुच्यते तत्र तत्कल्पना बीजाभावात्। तत्र इत्युक्ते प्रलये वृत्तिकल्पनायाः किमपि कारणं नास्ति, कोऽपि हेतुर्नास्ति। तस्मात् तत्र प्रलये वृत्तिः न कल्प्यते। यद्यपि तत्र कारणमेव तिष्ठति, अव्याकृताख्यं कारणमेव प्रलये तिष्ठति, तथापि प्रलये वृत्तेः कल्पनायां कोऽपि हेतुर्नास्ति। तत्र तत्कल्पना बीजाभावात्। तत्कल्पना इत्युक्ते वृत्तिकल्पना। वृत्तेः कल्पनायां किमपि बीजं नास्ति इत्युक्ते कोऽपि हेतुर्नास्ति इत्यभिप्रायः। वृत्तिरस्ति इत्यनुमाने कोऽपि हेतुर्नास्ति। हेतौ सत्यामेव किञ्चित् अनुमातुं शक्यते। यदि हेतुरेव नास्ति तर्हि तत्र किमपि अनुमातुं न शक्यते। प्रलयः अस्माकं प्रत्यक्षो नास्ति। प्रत्यक्षेण तत्र वृत्तिर्न सिद्ध्यति। प्रलये वृत्तिरस्ति वा न वा इति चेत् प्रत्यक्षेण वृत्तिरस्ति इति वक्तुं न शक्यते। कुतः प्रलयः अस्माकं प्रत्यक्षं न भवति। तर्हि अनुमातुं शक्यते वा इति चेत् अनुमातुमपि न शक्यते। कुतः अनुमानस्य कोऽपि हेतुर्नास्ति इति कृत्वा तत्र तत्कल्पना बीजाभावात्। प्रलये वृत्तिकल्पनायां बीजं किमपि नास्ति, कोऽपि हेतुर्नास्ति इति कृत्वा तत्र वृत्तिः न कल्प्यते। तस्मात् वृत्तिर्नास्ति इत्येव वक्तुं शक्यते। यदि कस्यचिद् वस्तुनः सत्त्वे किमपि प्रमाणं नास्ति चेत् तत् नास्ति इत्येव वक्तुं शक्यते। तस्मात् प्रलये वृत्तिर्नास्ति इति कृत्वा सुषुप्तिलक्षणस्य प्रलये अतिव्याप्तिर्न भवति। इह च सुखमहमस्वाप्सन्न किञ्चिदवेदिशम् इति सुप्तोत्थितस्य परामर्शात् अननुभवे च परामर्शानुपपत्तेः। यदि प्रलये वृत्तिकल्पने प्रमाणं किमपि नास्ति, तथैव सुषुप्तौ अपि वृत्तिकल्पने प्रमाणं न स्यात् इति कश्चन पृच्छेत्। तस्येदमुत्तरं सुषुप्तौ वृत्तेः कल्पनायां प्रमाणं वर्तते। किं तत् प्रमाणमिति चेत् इह च। इह इत्युक्ते सुषुप्तौ सुखमहमस्वाप्सन्न किञ्चिदवेदिशम् इति सुप्तोत्थितस्य परामर्शात्। सुप्तोत्थितस्य ईदृशः परामर्शो भवति, स्मृतिर्भवति। इयं स्मृतिरेव सुषुप्तौ वृत्तेः कल्पनायां बीजं भवति। कुतः इति चेत् अननुभवे च परामर्शानुपपत्तेः। यदि
सुषुप्तौ वृत्तिर्नास्ति तर्हि सुषुप्तौ किमप्यनुभूतं न स्यात्। यदि सुषुप्तौ किमपि अनुभूतं न स्यात् तर्हि तस्य स्मृतिर्न भवितुमर्हति। अननुभूतस्य कदापि स्मृतिर्न भवितुमर्हति इति अननुभवे च परामर्शानुपपत्तेः इति अनुपपत्तिः अर्थापत्तिरपि तत्र प्रमाणम्। अनुमानम् अपि प्रमाणम् इति वक्तुं शक्यते, अर्थापत्तिरपि प्रमाणम्। यदि सुप्तोत्थितस्य ईदृशः परामर्शः अस्माभिरनुभूयते, अस्माभिर्ज्ञायते, अयम् अनुभवः इयं स्मृतिः अयं परामर्शः सुषुप्तो वृत्तिं विना अनुपपन्नः। सुषुप्तो वृत्तिं विना परामर्शः अनुपपन्नः, तस्मात् सुषुप्तो वृत्तिः अस्ति इति अर्थापत्ति प्रमाणम् उच्यते। वस्तुतः पंचदश्यां प्रथमे प्रकरणे तु अनुमानम् एव प्रयुक्तम्। अनुमानम् अपि प्रयोक्तुं शक्यते, अर्थापत्तिरपि प्रमाणत्वेन प्रयोक्तुं शक्यते। अत्र तु अर्थापत्तिप्रमाणेन अर्थापत्तिप्रमाणम् एव सुषुप्तौ वृत्तिकल्पनायां बीजम् इति अत्रोच्यते। अननुभवे च परामर्शानुपपत्तेः इति। परामर्श अनुपपत्तिरेव सुषुप्तिकल्पनायां बीजम्, न सुषुप्तौ वृत्तिकल्पनायां बीजम् इत्यभिप्रायः। अंतःकरणोपरागकालीन अनुभवजन्यत्वाभावाच्च न तत्तोल्लेखाभावेऽपि स्मरणत्वानुपपत्तिः। इदानीम् अन्यस्य कस्यचित् चोद्यस्य परिहारमुच्यते। तत्किमिति चेत् प्रायः सर्वा अपि स्मृतिः तत्तोल्लेखपूर्विका भवति। यथा तं गजम् अद्राक्षम्, ह्यः अहं तं गजम् अद्राक्षम्। तं गजम् इति तत्तोल्लेखः वर्तते, तं गजम् अद्राक्षम् इति। तत्र तत्त्वस्य उल्लेखः, तत्पदस्य प्रयोगः प्रायः भवति। तं देवदत्तं ह्यः अद्राक्षम् इति तत्तोल्लेखो भवति। किन्तु सुषुप्तेः या स्मृतिर्भवति तत्र तत्तोल्लेखः नास्ति। सुखमहमस्वाप्सं न किञ्चिदवेदिशम् इत्यत्र तत्तोल्लेखः नास्ति। अहं तां सुषुप्तिम् अन्वभवम् इति उल्लेखो न भवति। तस्मात् तत्त्वोल्लेखाभावात् न किञ्चिदवेदिशम् इति यः अनुभवो वर्तते सः अनुभवः स्मृतित्वेनाभ्युपगन्तुं न शक्यते इति पूर्वपक्षिणः अभिप्रायः। न किञ्चिदवेदिशम् इति ज्ञानं स्मृतिः न भवितुमर्हति तत्तोल्लेखाभावात् इति तस्य अभिप्रायः। तत्र परिहारमिदमुच्यते। सुषुप्तौ
तत्तोल्लेखः कुतो न भवति इति चेत् तत्र अंतःकरणोपराग अभावात् तत्तोल्लेखो न भवति। तत्तोल्लेखः कदा भवति इति चेत् यदा अंतःकरणोपरागो वर्तते, इत्युक्ते यदा वृत्तिः अंतःकरणाश्रिता भवति, यदा अंतःकरणवृत्तिर्भवति तदा एव तत्तोल्लेखः भवितुमर्हति। किन्तु यदा अंतःकरणं नास्ति तदा तत्तोल्लेखः न भवितुमर्हति इति तस्य समाधानम्। अंतःकरणोपरागकालीनानुभवजन्यत्व अभावात् सुषुप्तिकालीनस्य अनुभवस्य वृत्त्यात्मकस्य अनुभवस्य अंतःकरणोपरागकालीन अनुभवजन्यत्व अभावात्, अत्र अनुभवस्य न स्मृतेः या स्मृतिर्भवति, सुप्तोत्थितस्य या स्मृतिर्भवति सा स्मृतिः केनचित् संस्कारेण जन्यते। सः संस्कारः केनचित् अनुभवेन जन्यते। सः अनुभवः कीदृशः अनुभवः इत्युक्ते अंतःकरणोपरागकालीनः अनुभवः न, किन्तु अंतःकरणोपराग अभावकालीनः अनुभवः। तादृशः अनुभवः संस्कारं जनयति। सः संस्कारः सुप्तोत्थितस्य स्मृतिं जनयति इति कृत्वा तस्यां स्मृतौ तत्तोल्लेखो न भवति इत्यभिप्रायः। अंतःकरणोपरागकालीनानुभवजन्यत्व अभावात्, अंतःकरणोपरागकाले इत्युक्ते अंतःकरण यस्मिन् काले अंतःकरणं वर्तते, यस्मिन् काले अंतःकरणम् एव वृत्तेराश्रयं भवति, इत्युक्ते जाग्रदवस्था स्वप्नावस्था च। जाग्रदवस्थायां स्वप्नावस्थायां च अंतःकरणं वर्तते। तदन्तःकरणम् एव वृत्तेः आश्रयत्वेन तिष्ठति, किन्तु सुषुप्तौ तथा न भवति इति कृत्वा अंतःकरणोपरागकालीनानुभवजन्यत्व अभावात् च तत्तोल्लेखाभावः। तत्तोल्लेखाभावे अपि तस्मिन् काले तत्तोल्लेखो न भवति, तथापि स्मरणत्वानुपपत्तिर्न, स्मरणत्वानुपपत्तिः नास्ति। यद्यपि तस्यां स्मृतौ तत्तोल्लेखो न भवति, तथापि तस्याः स्मरणत्वस्य स्मृतित्वस्य अनुपपत्तिर्नास्ति। तत्कस्मादित्युक्ते तत्तोल्लेखः स्मृतित्वे प्रयोजको न भवति। यत्र यत्र स्मृतित्वं तत्र तत्र तत्तोल्लेखत्वम् इति व्याप्तिर्नास्ति। इत्युक्ते तत्तोल्लेखः स्मृतित्वस्य प्रयोजकः न भवति इत्यभिप्रायः। स्मरणे तत्तोल्लेखनियमाभावाच्च सर्वस्मिन्नपि स्मरणे सर्वस्यामपि स्मृतौ तत्तोल्लेखः भवत्येव इति नियमः नास्ति। तत्तोल्लेखं विना अपि स्मृतित्वं सम्भवति। तस्मात् तत्तोल्लेखाभावेपि न किञ्चिदवेदिषम् इति वृत्तेः स्मृतित्वम् अभ्युपगम्यते इति दत्तोत्तरम्। भूयोऽपि पूर्वपक्षी चोदयति न किञ्चिदवेदिषम् इति यः अनुभवः
तत्र ननु न सुषुप्तौ मनसः उपरमात् तादृशवृत्त्यभावे अपि जाग्रत्काले एव सुखमहमस्वाप्सम् इत्यनुभवः कल्प्यताम् इति। न किञ्चिदवेदिशम् इति अनुभवः सुषुप्तौ न भवति इति कल्प्यताम्। सुषुप्तौ वृत्तिकल्पने काठिन्यं वर्तते पूर्वपक्षिणः। पूर्वपक्षी सुषुप्तौ वृत्तिम् अभ्युपगन्तुं न इच्छति, तस्मात् सः ब्रूयात् न किञ्चिदवेदिशम् इति अनुभवः। न किञ्चिदवेदिशम् इति जाग्रत्काले एव अनुभवो भवति इति कल्प्यताम् इति पूर्वपक्षी ब्रूयात्। तस्य उत्तरं जाग्रद्दशायाम् अस्वाप्सम् इत्यनुभवानुपपत्तेः। अस्वाप्सम् इति अनुभवः जाग्रद्दशायां भवितुं नार्हति। न किञ्चिदवेदिशम् इति यः अनुभवो वर्तते, न किञ्चिदवेदिशम् इति यः प्रत्ययो वर्तते सुप्तोत्थितस्य, अयं प्रत्ययः स्मृतिः इत्येव अभ्युपगन्तव्यं भवति। पूर्वपक्षी ब्रूयात् न किञ्चिदवेदिशम् इति प्रत्ययम् इति प्रत्ययः स्मृतिः इति न अभ्युपगम्यताम्। अयं प्रत्ययः अनुभवः इत्येव कुतो नाभ्युपगम्यताम् इति पूर्वपक्षी पृच्छति। तदा उत्तरमिदं न किञ्चिदवेदिशम् इति प्रत्ययः कदा भवति? सुखमहमस्वाप्सम् न किञ्चिदवेदिशम् इति यः प्रत्ययः भवति सः जाग्रद्दशायां भवति। जाग्रद्दशायां वर्तमानः अयं प्रत्ययः अनुभवः इति कल्पयितुं न शक्यते। कुतः? जाग्रद्दशायाम् अस्वाप्सम् इति प्रत्ययः अनुभवः भवितुं नार्हति। अस्वाप्सम् इति तु भूतकालव्यपदेशो वर्तते। यस्मिन् प्रत्यये भूतकालव्यपदेशो वर्तते सः प्रत्ययः तस्यामेव दशायां भवितुं नार्हति। अपि च अस्वाप्सम् इत्यनुभवः कथं जाग्रत्काले भवितुमर्हति? अस्वाप्सम् इति सुषुप्तेर्व्यपदेशो भवति। तादृशः अनुभवः इदानीं जाग्रत्काले कथं भवितुमर्हति इति कृत्वा तस्य प्रत्ययस्य न किञ्चिदवेदिशं सुखमहमस्वाप्सम् इति प्रत्ययस्य अनुभवत्वं स्वीकर्तुं न शक्यते। तस्मात् तस्य स्मृतित्वम् एव अभ्युपेयं भवति। तस्याः स्मृतेरुपपादनार्थं सुषुप्तौ वृत्तिरपि अभ्युपगन्तव्या भवति इत्यभिप्रायः। जाग्रद्दशायाम् अस्वाप्सम् इति अनुभवानुपपत्तेः। इदानीं पूर्वपक्षी पुनः एवं चोदयेत्। न किञ्चिदवेदिशम् इत्यस्य स्मृतित्वम् अपि न अभ्युपगम्यताम्, अनुभवत्वम् अपि न अभ्युपगन्तव्यम्। अनुभवत्वमपि न अभ्युपगम्यताम्। किन्तु सुषुप्तिः अस्ति इत्यत्र अनुमानम् एव प्रमाणम्। तत्र प्रत्यक्षम् अपि न प्रमाणम्, स्मृतिरपि न प्रमाणम्। मम कञ्चित् कालं सुषुप्तिः आसीत् इत्यत्र किं प्रमाणम् इत्युक्ते तत्र प्रत्यक्षम् अपि न प्रमाणम्। प्रत्यक्षं न भवितुमर्हति। कुतः? इदानीं जाग्रत्काले प्रत्यक्षं न भवितुमर्हति। साक्षादनुभवोऽपि न भवितुमर्हति जाग्रत्काले।
स्मृतित्वम् अपि पूर्वपक्षी अभ्युपगन्तुं नेच्छति। तस्मात् पूर्वपक्षी ब्रूते सुषुप्तौ अनुमानम् एव प्रमाणं स्यात्। कीदृशम् अनुमानम् इत्युक्ते तत्र व्याख्यातृभिः अनुमानं प्रदर्श्यते। स्वप्नजागरयोर्मध्यकालः सुषुप्तिमान् ज्ञानसामान्याभावात् जन्यज्ञानसामान्याभावाद्वा इति अनुमानम् अस्ति इति पूर्वपक्षी ब्रूते। स्वप्नजागरयोर्मध्यकालः सुषुप्तिमान्, अस्माभिः स्वप्नः अनुभूयते, ततः परं जाग्रदवस्था अनुभूयते। तयोः कालयोर्मध्ये किमपि ज्ञानं नास्ति, तत्र ज्ञानसामान्याभावो वर्तते। इति ज्ञानसामान्याभावं हेतुत्वेन स्वीकृत्य सुषुप्तिः अनुमीयताम् इति पूर्वपक्षी ब्रूयात्। तत्र वयम् एवं पृच्छामः, यदि ज्ञानाभावस्य स्वप्नजागरयोः यः मध्यकालो वर्तते, तस्मिन् काले ज्ञानाभावः आसीत् इत्यत्र किं प्रमाणम्? यदि तत्कालविषयिका स्मृतिः नाभ्युपगम्यते, तत्काले ज्ञानाभावविषयिका स्मृतिर्नाभ्युपगम्यते, तर्हि तत्र ज्ञानाभावः आसीदित्यत्र किं लिङ्गम् इति प्रष्टव्यं भवति। यदि स्मृतिरेव नास्ति तर्हि तस्मिन् काले ज्ञानाभावः आसीदित्यत्रापि प्रमाणं किमपि न वक्तुं शक्यते। इत्येव अभिप्रेत्य सिद्धान्ती ब्रूते लिङ्गाभावेन तस्मिन् सुषुप्तेः अनुमाने यदि स्मृतिर्न स्वीक्रियते चेत् अन्यत् किमपि लिङ्गं नास्ति। लिङ्गाभावेन तत्र सुषुप्तेः अनुमाने किमपि लिङ्गम् अन्यत् नास्ति। अपि च आश्रयासिद्ध्या च यदि स्मृतिरेव नास्ति तर्हि स्वप्नजागरयोर्मध्यकालः इति यः आश्रयः उच्यते, यः पक्षः उच्यते, सः पक्षः एव न सिद्ध्यति। मध्यकालः आसीदित्यत्र किं प्रमाणं यदि स्मृतिरेव नास्ति? आश्रयासिद्धिः इत्युक्ते पक्षे एव प्रमाणं नास्ति। तादृशः पक्षः अस्ति इत्यत्रापि किमपि प्रमाणं नास्ति। इति आश्रयासिद्ध्या लिङ्गाभावाच्च अनुमानस्य असम्भवात् सुषुप्तौ किमपि अन्यत् अनुमानम् अपि न शक्यते। इति कृत्वा सुषुप्तेः सिद्ध्यर्थं न किञ्चिदवेदिशं सुखमहमस्वाप्सम् इति ज्ञानस्य स्मृतित्वम् अङ्गीकार्यं भवति, काप्यन्या गतिर्नास्ति इत्यभिप्रायः। अहङ्कारस्तु उत्थानसमये एव अनुभूयते। सुषुप्तौ अहङ्कारः नास्ति। अहङ्कारः इत्युक्ते अत्र अन्तःकरणम् एव अहङ्कारत्वेन विवक्षितमस्ति। अहङ्कारस्तु उत्थानसमये एव अनुभूयते। सुषुप्तिसमये अहङ्कारः नास्ति इति कृत्वा अहङ्कारः तस्मिन् समये नानुभूयते, किन्तु उत्थानसमये एव
जाग्रत्समये एव अनुभूयते। सुप्तादुत्थितस्य एव अहङ्कारः अनुभूयते। एवं सति सुषुप्तिविषयिका या स्मृतिर्भवति सुखमहमस्वाप्सम् इति, तत्र अहम् इति अहङ्कारः निर्दिश्यते खलु। तत्र अहम् इति अहङ्कारस्य परामर्शः कथं भवितुमर्हति इति चोद्यमायाति। यदि सुषुप्तौ अहङ्कारः एव नास्ति, अहङ्कारः इत्युक्ते यः अहं प्रत्ययस्य विषयो भवति, यत् अन्तःकरणम् अहम् इति प्रत्ययस्य विषयो भवति, सः अहङ्कारः इत्युच्यते। यदा वयम् अन्तःकरणम् अहम् इति तस्मिन् अभिमानं कुर्मः, तदा सः अहङ्कारः इत्युच्यते। तादृशः अहङ्कारः सुषुप्तौ नास्ति इति कृत्वा सुषुप्तिविषयिकायां स्मृतौ अहम् इति अहङ्कारस्य उल्लेखः कथं भवितुमर्हति इति चोद्यम्। तस्य इदानीं परिहारः उच्यते। सुषुप्तौ लीनत्वेन तस्य अननुभूतत्वात् स्मरणानुपपत्तेः अहङ्कारः सुषुप्तौ लीनस्तिष्ठति। लीनस्य अहङ्कारस्य तस्य सुषुप्तौ अनुभवः न सम्भवति। अननुभूतत्वात् सुषुप्तौ अहङ्कारः अननुभूतः। तस्मात् तस्य अहङ्कारस्य स्मरणं नोपपद्यते। यत् अनुभूतमेव नास्ति तस्य स्मरणम् उत्थितस्य न उपपद्यते। एवं सति अहम् अस्वाप्सम् इति स्मृतिः कथम् उपपद्यते इति चेत्, सुषुप्तौ वस्तुतः साक्षी अनुभूतः अस्ति। सुषुप्तौ साक्षी अनुभूतः अस्ति। तत्र साक्षिविषयिका काचित् वृत्तिः अङ्गीक्रियते। तस्मात् सुषुप्तौ अनुभूतः साक्षी जाग्रद्दशायां स्मर्तुं शक्यते। अपि च जाग्रद्दशायां यत् स्मरणं भवति तस्य आश्रयः साक्षी भवति। स्मरणस्य आश्रयः साक्षी भवति। अपि च यः अहङ्कारः अस्ति तस्य अहङ्कारस्यापि आश्रयः साक्षी एव भवति। इति कृत्वा अहङ्कारस्य अहङ्कारस्य स्मरणस्य च जाग्रद्दशायां सामानाधिकरण्यं भवति। यः अहङ्कारः साक्षिणम् आश्रित्य तिष्ठति सः एव साक्षी स्मरणस्य आश्रयो भवति। इति कृत्वा अहङ्कारस्य स्मरणस्य च एकाश्रयनिष्ठत्वं भवति। इति कृत्वा तत्र अहङ्कारस्य स्मरणस्य च सम्बन्धो भवति। तस्मादेव अस्माकम् ईदृशः प्रत्ययो भवति अहं सुखमस्वाप्सम् इति। न तु वस्तुतः तत्र अहङ्कारः स्मर्यते इत्यभिप्रायः। तत्र दृष्टान्तः कश्चिदुच्यते।
मुखप्रतिबिम्बाश्रये दर्पणे जपाकुसुमलौहित्याध्यासेन रक्तं मुखम् इति प्रतीतिवत् अहङ्काराश्रयतया साक्षिचैतन्यस्य स्मरणाश्रयत्वात् अहमस्वाप्सम् इति सामानाधिकरण्यप्रतीतिः न पुनः अहं सुखी इति वत् आश्रयतया। मुखप्रतिबिम्बाश्रये दर्पणे केनचित् दर्पणे मुखस्य प्रतिबिम्बं दृश्यते इत्युक्ते मुखप्रतिबिम्बस्य आश्रयभूतः दर्पणः। तस्मिन्नेव दर्पणे जपाकुसुमलौहित्यम् अपि अध्यस्तं भवति। एकस्मिन्नेव दर्पणे मुखं प्रतिबिम्बति इत्युक्ते मुखप्रतिबिम्बस्य आश्रयभूतः दर्पणः। वस्तुतः प्रतिबिम्बः अपि अध्यासः एव। मुखं दर्पणे अध्यस्तं भवति। मुखस्य अध्यासस्य आश्रयः दर्पणः। तस्मिन्नेव दर्पणे जपाकुसुमस्य लौहित्यम् अपि अध्यस्तं भवति इत्युक्ते दर्पणस्यैव सम्मुखे जपाकुसुमम् अपि वर्तते इति कृत्वा जपाकुसुमस्य लौहित्यम् अपि दर्पणे प्रतिबिम्बति, दर्पणे अध्यस्तं भवति इति कृत्वा दर्पणम् अध्यासद्वयस्य आश्रयो भवति। युगपत् द्वयोः अध्यासयोः आश्रयो भवति। मुखप्रतिबिम्ब अध्यासस्य जपाकुसुमलौहित्याध्यासस्य च। इदानीं किं भवति इति चेत् दर्पणे अध्यस्तं लौहित्यं मुखसम्बन्धेन भाति, मुखे सम्बद्धं भाति। तस्मादस्माभिरनुभूयते मम मुखं लोहितं रक्तम् इति। ईदृशः अस्माकम् अनुभवः भवितुमर्हति, मम मुखं रक्तम् इति। अत्र किं भवति, वस्तुतः साक्षात् लौहित्यस्य मुखे अध्यासो न भवति। लौहित्यस्य दर्पणे अध्यासः अभूत्। सः एव दर्पणः मुखप्रतिबिम्बस्यापि आश्रयः इति कृत्वा परम्परया लौहित्यस्य मुखस्य च सम्बन्धः अस्माभिरनुभूयते। परम्परया लौहित्यं मुखे अध्यस्तं भवति। तथैव अत्रापि किं भवति, अहङ्कारः अपि साक्षिणि अध्यस्तो वर्तते। साक्षी एव अहङ्कारस्य आश्रयो भवति। सः एव साक्षी स्मृतेरपि आश्रयः भवति इति कृत्वा द्वयोः सामानाधिकरण्यं सिद्ध्यति इति कृत्वा तयोः सम्बन्धः अस्माकं प्रतीयते। अहं सुखमस्वाप्सम् इति अहङ्कारेण सह सुषुप्त्यनुभवस्य सामानाधिकरण्यं प्रतीयते। तस्मादेव अहं सुखमस्वाप्सम् इति प्रतीतिरस्ति, न तु तत्र अहङ्कारस्य स्मृतिः इति। मुखप्रतिबिम्बाश्रये दर्पणे जपाकुसुमलौहित्याध्यासेन यः दर्पणः मुखप्रतिबिम्बस्य आश्रयः, सः एव दर्पणः जपाकुसुमलौहित्यस्यापि
अध्यासस्य आश्रयो भवति। तस्मात् लौहित्यस्य मुखस्य च परंपरया संबंधो भवति, एकाश्रयनिष्ठत्वात् संबंधो भवति इति कृत्वा रक्तं मुखम् इति प्रतीतिः, रक्तं मुखम् इति प्रतीतिवत् अहंकाराश्रयतया साक्षिचैतन्यस्य, साक्षिचैतन्यम् अहंकारस्य आश्रयो भवति, स्मरणाश्रयत्वात् तदेव साक्षिचैतन्यं स्मरणस्याप्याश्रयो वर्तते इति कृत्वा अहम् अस्वाप्सम् इति, अहम् अस्वाप्सम् इति तिङन्तस्य अहम् इत्यनेन सामानाधिकरण्यं प्रतीयते। अहमस्वाप्सम् इति सामानाधिकरण्यप्रतीतिः न पुनः अहं सुखीतिवत् आश्रयतया, यथा जाग्रत्काले यदा अहं सुखी इत्यनुभवो भवति तदा सुखस्य आश्रयतया अहंकारः प्रतीयते, किन्तु सुषुप्तिविषये तथा नास्ति। अस्वाप्सम् इत्यस्य आश्रयः, अस्वाप्सम् इति सुषुप्त्यनुभवस्य आश्रयः वस्तुतः अहंकारो न भवति। अस्वाप्सम् इत्यस्य अनुभवस्य आश्रयः साक्षी एव भवति। कुतः? तस्यामवस्थायाम् अहंकारः नास्ति। तस्मात् आश्रयतया अस्वाप्सम् इति प्रतीतिः, आश्रयतया इत्युक्ते अहंकाराश्रयतया अस्वाप्सम् इति प्रतीतिः न भवितुमर्हति। न पुनः अहं सुखीतिवत्, यथा जाग्रद्दशायां कस्यचित् अहं सुखीति प्रत्ययो भवति, तत्र सुखस्य आश्रयतया अहंकारः प्रतीयते, किन्तु वस्तुतः सुषुप्तौ अहंकारस्य आश्रयत्वं नास्ति। तथापि जाग्रद्दशायाम् अहं सुखमस्वाप्सम् इति प्रतीतिर्भवति। तत् कथम् इत्येतत् इदानीम् उपपादितम्। अत्र साक्षिचैतन्यस्य स्मरणाश्रयत्वादित्युक्तमस्ति। स्मरणस्य आश्रयः साक्षिचैतन्यम् इति सिद्धान्तिना अभिहितम्। तत् कथमुक्तम् इति चेत् स्मृतिसंशयविपर्ययाणां साक्षिचैतन्याश्रयत्वनियमात् अहंकारस्य च प्रमाणजन्यज्ञानाश्रयत्वनियमात् प्रमात्वेनैव तत्कार्यतावच्छेदात् अप्रमात्वावच्छेदेन च अविद्यायाः एव कारणत्वात्। सिद्धान्ते एवं नियमो वर्तते। ज्ञानं द्विविधम्। किं द्विविधम् इति चेत् प्रमा अप्रमा इति। प्रमा इत्युक्ते प्रमाणजन्यं ज्ञानं, यथार्थज्ञानं प्रमा इत्युच्यते। तद्भिन्नं सर्वमपि ज्ञानम् अप्रमा इत्युच्यते। प्रमाभिन्नं सर्वमपि ज्ञानम् अप्रमा इत्युच्यते। प्रमायाः कारणम् अहंकारः इत्यभ्युपगम्यते। प्रमा अपि काचित् वृत्तिः प्रमावृत्तिरूपा एव भवति। प्रमारूपा या वृत्तिर्भवति सा वृत्तिः अन्तःकरणे भवति
इत्यभ्युपगम्यते। प्रमाविलक्षणा या वृत्तिरस्ति, अप्रमारूपा प्रमाभिन्ना या वृत्तिरस्ति, सा वृत्तिः अंतःकरणवृत्तिः इति सिद्धान्तिना नाभ्युपेयते। किन्तु तस्याः वृत्तेः उपादानम् अविद्या इत्येव सिद्धान्तिना अभ्युपेयते। प्रमाभिन्ना या वृत्तिरस्ति सा अविद्यावृत्तिः इति। अविद्यावृत्तिरित्युक्ते अविद्या एव तस्याः वृत्तेः उपादानम् इति। अप्रमावृत्तेः उपादानम् अविद्या इति। इत्युक्ते अस्माकम् अंतःकरणे स्थिता अविद्या संशयादि अप्रमावृत्तिरूपेण विपरिणमते इति सिद्धान्तिनः अभ्युपगमः। यदि अविद्या वृत्तिरूपेण विपरिणमते तर्हि अविद्या तस्याः वृत्तेः परिणाम्युपादानं भवति। यदि अविद्या परिणाम्युपादानं भवति तर्हि अविद्यायाः आश्रयभूतः साक्षी तस्याः वृत्तेः विवर्त उपादानं भवति। अस्माभिः उपादानद्वयं स्वीक्रियते। एकं परिणाम्युपादानम्, अपरं विवर्तोपादानम् इति। तत्र अविद्या परिणाम्युपादानम् इत्युच्यते। कुतः? अविद्या परिणमते। यत् परिणमते, वृत्त्याकारेण यत् परिणमते तत् परिणाम्युपादानम् इत्युच्यते। तस्य परिणाम्युपादानस्य आश्रयभूतं यत् चैतन्यमस्ति तत् चैतन्यं विवर्तोपादानम् इत्युच्यते। विवर्तोपादानमेव क्वचित् आश्रयशब्देन व्यवह्रियते। अत्रापि स्मरणाश्रयत्वात्, साक्षिचैतन्यस्य स्मरणाश्रयत्वादित्यनेन इदमेव विवक्षितम्। साक्षिचैतन्यं स्मरणात्मकवृत्तेः विवर्तोपादानं भवति इत्यभिप्रायः। तत्र परिणाम्युपादानम् अविद्या, विवर्तोपादानं साक्षिचैतन्यम्। स्मृति संशय विपर्ययाणां साक्षिचैतन्याश्रयत्वनियमात्। साक्षिचैतन्याश्रयत्वनियमात् इत्युक्ते स्मृति संशय विपर्ययाः अविद्यावृत्तयः इत्युक्ते अविद्या तेषां परिणाम्युपादानं, न तु अंतःकरणं। तस्मात् अविद्यायाः आश्रयभूतः साक्षी तेषामपि आश्रयः विवर्तोपादानम् इत्यभिप्रायः। अहंकारस्य च इदानीं प्रमाणजन्यं यज्ञानं वर्तते। प्रमाणजन्यं ज्ञानं प्रमा इत्युच्यते। प्रमायाः आश्रयः कः इति चेत् अहंकारः प्रमायाः आश्रयः इति स्वीक्रियते। अहंकारस्य च प्रमाणजन्यज्ञानाश्रयत्वनियमात् अहंकारः प्रमाणजन्यज्ञानस्य आश्रयो भवति। इत्युक्ते अहंकारावच्छिन्नं यच्चैतन्यमस्ति, अंतःकरणावच्छिन्नं यच्चैतन्यमस्ति तत् चैतन्यम्, अंतःकरणावच्छिन्नं चैतन्यं प्रमाणजन्यज्ञानस्य आश्रयो भवति इत्यभिप्रायः। इत्युक्ते अंतःकरणं प्रमाणजन्यज्ञानस्य उपादानं भवति। अंतःकरणं
प्रमाणजन्यज्ञानस्य उपादानं भवति। तस्मात् अंतःकरणावच्छिन्नं यत् चैतन्यमस्ति तत् चैतन्यं तस्य आश्रयत्वेन स्वीक्रियते। प्रमाणजन्यज्ञानाश्रयत्वनियमात् प्रमात्वेनैव तत्कार्यतावच्छेदात् अहंकारस्य यत् कार्यं वर्तते इत्युक्ते अहंकारजन्य या वृत्तिरस्ति सा वृत्तिः तस्याः वृत्तेः अवच्छेदकं प्रमात्वम् इत्युच्यते। इत्युक्ते प्रमात्वावच्छिन्नकार्यस्य कारणं भवति अहंकारः इति। प्रमात्वेनैव तत्कार्यतावच्छेदात् अहंकारस्य यत् कार्यं वर्तते तस्मिन् कार्ये कार्यता अस्ति। अहंकारस्य कार्यम् अहंकारस्य कार्यं कश्चित् वृत्तिविशेषः वृत्तिविशेषः अहंकारस्य कार्यं भवति। तस्मिन् कार्ये कार्यता अस्ति। तस्याः कार्यतायाः अवच्छेदकं किम् इति चेत् प्रमात्वं तस्याः कार्यतायाः अवच्छेदकं भवति। इत्युक्ते यत् अहंकारस्य कार्यं भवति तत् प्रमा एव भवति इत्यभिप्रायः। प्रमात्वेनैव तत्कार्यतावच्छेदात् अहंकारस्य कार्ये वर्तमाना कार्यता प्रमात्वेन अवच्छिन्ना भवति। इत्युक्ते सा कार्यता प्रमात्वात् बहिर्भूता न तिष्ठति। यत्र यत्र अहंकारस्य कार्यता अस्ति यस्यां वृत्तौ अहंकारस्य कार्यता अस्ति तत्र प्रमात्वम् अप्यस्ति इत्यभिप्रायः। अहंकारस्य कार्यता अस्ति किन्तु प्रमात्वं नास्ति इति न भवितुमर्हति। तदा एव प्रमात्वावच्छिन्ना कार्यता इत्युच्यते। कार्यता प्रमात्वेन अवच्छिन्ना अस्ति इत्युक्ते प्रमात्वं विहाय कार्यता अन्यत्र स्थातुं नार्हति। यत्र प्रमात्वमस्ति यस्मिन् परिधौ प्रमात्वमस्ति तस्मिन्नेव कार्यता तिष्ठति। अप्रमात्वावच्छेदेन च अविद्यायाः एव कारणत्वात्। अप्रमात्वावच्छेदेन इत्युक्ते याः वृत्तयः अप्रमाः भवन्ति तासाम् अविद्यायाः एव उपादानत्वम् अस्माभिः स्वीक्रियते। अत एव अनाप्तवाक्यादि जन्यपरोक्षविभ्रमोऽपि अविद्यावृत्तिरेव इत्यभ्युपगमो वेदान्तविदाम्। अत एव एतस्मादेव हेतोः अनाप्तवाक्यादिजन्यपरोक्षविभ्रमोऽपि केनचित् अनाप्तेन, अनाप्तः इत्युक्ते यः विश्वासयोग्यो न भवति तस्य वाक्यं प्रमाणत्वेन स्वीकर्तुं न शक्यते तादृशः अनाप्तः इत्युच्यते। अनाप्तवाक्यादिजन्यपरोक्षविभ्रमोऽपि
वाक्यात् परोक्षविभ्रमो जायते। इत्युक्ते कस्मिंश्चित् परोक्षे विषये भ्रमः जायते। यथा स्वर्गे वा अन्यत्र क्वचित् अन्यत्र कस्मिंश्चित् देशे किञ्चिदस्ति इति विभ्रमः जायते। यथा काश्यां कश्चन अस्ति, सो काश्यां ये जनाः सन्ति तेषां शृङ्गाः सन्ति इति विभ्रमः इति मन्यताम्। परोक्षविभ्रमे अपि विभ्रमोऽपि अविद्यावृत्तिरेव। यदि परोक्षविभ्रमः भवति तादृशः विभ्रमः अपि अविद्यावृत्तिरेव, न तु अन्तःकरणवृत्तिः। इत्यभ्युपगमो वेदान्तविदाम् इति वेदान्तविदः अभ्युपगच्छन्ति। अत्र किञ्चित् शोधनीयं भवति। मया पूर्वं प्रायः अहङ्कारः चैतन्यमित्युक्तमासीत्। तत् चैतन्यं न, अहङ्कारः अन्तःकरणमेव अहङ्कारः इत्यनेन विवक्षितमत्र। अन्तःकरणम् एव अहङ्कारः इत्यनेन विवक्षितम्। अहङ्कारः उपादानकारणं भवति, इत्युक्ते परिणाम्युपादानं भवति। अहङ्कारपरिणामः एव प्रमावृत्तिर्भवति। तदा अहङ्कारावच्छिन्नं चैतन्यं प्रमात्रचैतन्यम् इत्युच्यते। प्रमात्रचैतन्यं तस्य आश्रयो भवति। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।